सरल भाषा संस्कृतं सरस भाषा संस्कृतं सरस सरल मनोज्ञ मंगल देव भाषा संस्कृतं मधुर भाषा संस्कृतं मृदुल भाषा संस्कृतं मृदुल मधुर मनोहरामृततुल्य भाषा संस्कृतं देव भाषा संस्कृतं वेद भाषा संस्कृतं भेदभाव विनाशकं खलु दिव्य भाषा संस्कृतम् अमृत भाषा संस्कृतं अतुल भाषा संस्कृतं सुकृति जनहृति परिलसित शुभवरद भाषा संस्कृतम् भुवन भाषा संस्कृतं भवन भाषा संस्कृतं भरत भुवि परिलसित काव्य मनोज्ञ भाषा. Namaste. Welcome to Bharatiya Kala Samskriti's 4th annual cultural event. Bharatiya Kala Samskriti, a not-for-profit organization, was founded in 2016 with the vision of promoting Indian arts and culture. As part of this vision, we conduct music and dance recitals, Sanskritam study groups, and also sponsor scholarships to deserving students of arts. Bharatiya Kala Samskriti, in collaboration with Sumaniketan, a not-for-profit school for the underprivileged, conducts Sumanjali, an annual cultural event to bring more awareness among the underprivileged children about our Indian arts and culture. Swanubhava, an initiation of Sri T.M. Krishnagaru to promote our Indian arts and culture among children, was first conducted in Hyderabad by Bharatiya Kala Samskriti. Bharatiya Kala Samskriti has also conducted several workshops in the past 4 years in Carnatic music, music therapy and dance. Our sincere gratitude to all the volunteers, sponsors and donors without whose help and support this would not have been possible. We are very happy to have you all join us for our 4th annual cultural event. Thank you. Namaste. Welcome to this week's episode of Bharatiya Kala Samskriti's 4th annual cultural event. Thank you all for being a part of our celebrations and encouraging us by watching and sharing your comments. In our Sanskritam series, hope you are enjoying the various presentations by students of our Samskrita Kalashala. Most of these participants have started their journey of learning Sanskritam just a few months ago, and as you can see, are thoroughly enjoying learning the divine language. As part of promoting our Indian culture, Bharatiya Kala Samskriti has been conducting free Sanskritam classes for the past 4 years, majorly following the guidelines of Samskrita Bharati, a not-for-profit organization working towards the revival of Sanskritam. Tune in every Tuesday to our YouTube channel to watch and enjoy the presentations by students of our Kalashala in this divine language. Thank you. सरल भाषा संस्कृतं सरस भाषा संस्कृतं सरस सरल मनोज्ञ मंगल देव भाषा संस्कृतम् हरि ओम् सर्वेभ्यः नमस्कारः। मम नाम प्रशस्ता। अहम् अद्य फलानि पुष्पाणि संख्या च वदामि। ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरुवे नमः। अहं फलानि वदामि। सेवफलं, कदलीफलं, आम्रफलं,
फलम मधुकर्कटी कलिंगम द्राक्षफलम पनसफलम खर्जूरः दन्तबीजः अहं पुष्पाणि वदामि कमलं जपाकुसुमं सेवन्तिका मल्लिका जति पारिजातं शंखपुष्पं चंपकपुष्पं मुकुलम् अहं संख्यः वदामि एका द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश धन्यवादः सरल भाषा संस्कृतं सरस भाषा संस्कृतं अभिषेका मानसा भोजनं सिद्धमस्ति आगच्छताम् आं मातः आगच्छामि आं मातः आगच्छामि भवती अद्य का शाकाः पचति अद्याहं पालकायाः सूपं गृञ्जनकं मिलित्वा निष्पावस्य व्यञ्जनं बिम्बफलस्य उपसेचनं सारं च पचामि पर्पटाः अपि सन्ति प्रथमं कं परिवेशयामि प्रथमं सूपम् उपसेचनं च परिवेशयतु अस्तु मानसा कं परिवेशयामि व्यञ्जनं परिवेशयतु अस्तु व्यञ्जनं वा खादतु माम् अभिषेका खादतु मातः व्यञ्जनं बहु समीचीनमस्ति धन्यवादः खादतु मातः पर्पटं ददातु अस्तु अभिषेका व्यञ्जनं परिवेशयामि वा न परिवेशयतु किमर्थं मह्यं निष्पावः न रोचते पुत्रौ इदानीम् अस्माभिः अस्माकं रोगनिरोधकशक्तिः वृद्धिः करणीयः अतः सर्वाणि शाकानि फलानि च खादनीयानि खादतु आं स्वल्पमेव परिवेशयतु स्वल्पमेव परिवेशयामि मानसा सूपं परिवेशयामि वा आम् पर्पटमपि ददातु अस्तु सूपम् आवश्यकं वा न अद्य कक्षायां कानि कानि नूतनविषयाणि जानीतः कोऽपि नास्ति आगामिसप्ताहे परीक्षाः भविष्यति इति प्रकटितः परीक्षा कथं लेखनीयम्
अन्तर्जालस्य माध्यमेन लेखिष्यामः। अपि सत्यम्? सत्यम्। उत्तमं, समीचीनं। मानस, सारं परिवेशयामि वा? न, दधिं परिवेशयतु। सारमपि खादतु। सारः जीर्णशक्तिं वृद्धिं करिष्यति। अनन्तरं दधिं खादतु। अस्तु। मातः दधिं परिवेशयतु। अस्तु। अन्नम् आवश्यकं वा? आम्। पर्याप्तम्। मानस, दधिं परिवेशयामि वा? आम्, पर्याप्तम्। मातः, मिष्टकम् अस्ति वा? न, मानस। चिन्ता मास्तु। श्वः करिष्यामि। अस्तु। भोजनं सम्पूर्णम्। भोजनं सम्पूर्णम्। नमस्कारं। मम नाम नीलिमा। एतौ मम पुत्रौ। मम नाम अभिषेकः। मम नाम मानसः। संस्कृते सम्भाषणं कर्तुं मम इच्छा। एतत् अस्माकं लघु प्रयत्नं। नमस्कारः। सरल भाषा संस्कृतं, सरस भाषा संस्कृतम्। हरि ओम्। सर्वेभ्यः नमस्कारः। मम नाम नेहा। अहमिदानीम् एकं सुभाषितं वदामि। शास्त्राणि अधीत्यपि भवन्ति हि मूर्खः, यस्तु क्रियावान् पुरुषः स विद्वान्। सुचिन्तितं चौषधमातुराणां नानामात्रेण करोति आरोग्यम्। अर्थात जिस व्यक्ति ने केवल शास्त्रों का सैद्धांतिक अध्ययन ही किया है तथा ज्ञान को व्यावहारिक रूप नहीं दिया, वह वस्तुतः मूर्ख ही है। जो व्यक्ति क्रियावान है वही वास्तव में विद्वान है। जिस प्रकार औषधि के बारे में भली भांति विचार मात्र करने से ही रोग दूर नहीं हो जाता, अपितु औषधि का सेवन करने से ही रोग दूर होते हैं, उसी प्रकार ज्ञान को व्यावहारिक रूप जीवन में देना पड़ता है। अहम इदानीम इतोपि सुभाषितं वदामि। आयत्यां गुणदोषज्ञः तदात्वे क्षिप्रः निश्चय, अतीते कार्यशेषज्ञो विपदा नाभिभूयते। अर्थात जो व्यक्ति किए जाने वाले कार्य के गुण व दोष को जानता है, आवश्यक विषयों पर शीघ्र निर्णय लेता है तथा जानता है कौन सा कार्य बचा हुआ है, वह सब प्रकार की विपत्तियों से बचा रहता है। धन्यवाद। सरल भाषा संस्कृतं, सरस भाषा संस्कृतं, सरस सरल मनोज्ञ